नमः सर्वेभ्यः अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। अद्यतनविषयः अस्ति कालः अनन्तरं दिक्। कालस्य लक्षणम् अस्ति दीपिकायां तत्र तर्कसङ्ग्रहग्रन्थे अतीतादिव्यवहारहेतुः कालः स च एको विभुः नित्यः च। इदानीं दीपिकाग्रन्थे उक्तं कालः लक्षयति अतीतेति सर्वाधारः कालः सर्वकार्यनिमित्तकारणम् इति अस्ति। तर्हि अतीतादिव्यवहारहेतुः कालः स च एकः विभुः नित्यः च। तर्हि अतीतः अतीतकालः वर्तमानकालः भविष्यत्कालः इत्यादि व्यवहारं प्रति कारणमस्ति, निमित्तकारणमस्ति कालः। कारणं त्रिविधम् इति अग्रे वयं पश्यामः। समवायिकारणम्, असमवायिकारणं, निमित्तकारणं। यत् कारणं समवायिकारणं नास्ति, असमवायिकारणं नास्ति, तद् निमित्तकारणं। कालः अतीतादिव्यवहारं प्रति निमित्तकारणम् इति वयं वदामः। अत्र वस्तुतः कालः अतीतादिव्यवहारहेतुः कालः वस्तुतः तत्र कालः असाधारणकारणमस्ति अतीतादिव्यवहारं प्रति। व्यवहारः इत्युक्ते ज्ञानजनकशब्दप्रयोगः। वस्तुतः कालः एकः एव, सः अखण्डः पदार्थः। तर्हि यद्यपि कालः एकः तथापि एतादृशव्यवहारः अस्ति खलु लोके। क्षणं, दिनं, मासः, संवत्सरः इत्यादि भेदाः दृश्यन्ते। कथम् एतादृशभेदः इति चेत् एतादृशभेदः तु वास्तविकः नास्ति, अपि तु उपाधिकृतः भेदः। यदा सूर्यस्य क्रिया, अत्र सूर्यस्य क्रिया एव उपाधिः। यथा एकः एव स्फटिकमणिः तत्र जपाकुसुमस्य सान्निध्यात् रक्तवर्णेन प्रतीयते, तथैव एकः एव कालः सूर्यक्रियायाः सम्बन्धात् तत्र दिनं, मासः, संवत्सरः इत्येवं रीत्या व्यवहारः वर्तते। कालः विभुः सर्वमूर्तद्रव्यसंयोगी नित्यः वर्तते। कालस्य उत्पत्तिनाशः नास्ति। सर्वमूर्तद्रव्यसंयोगी इत्युक्ते अत्र सर्वेषां मूर्तद्रव्याणां कालस्य संयोगः वर्तते। सर्वाधारः कालः सर्वकार्यनिमित्तकारणं। तर्हि यत्र कुत्रापि तत्र काचित् क्रिया जायते तत्र कालस्य व्यवहारः वर्तते। इदानीं घटस्य निर्माणं जायते चेत् इदानीं घटस्य निर्माणम् इति वयं वदामः, अथवा श्वः घटस्य निर्माणम्, अथवा ह्यः घटस्य निर्माणं जातम् इति। एतादृशव्यवहारः यत्र भवति तत्र तु कालस्य प्रसङ्गः अस्ति एव। अतः कालः सर्वाधारः, सर्वेषां कालिकसम्बन्धेन काले वर्तते, सर्वेषां सम्बन्धः काले वर्तते। तर्हि सामान्यतया कार्याणां तत्र साधारणकारणम्, असाधारणकारणम् इति वर्तते। यथा घटस्य उत्पत्तौ कपालः असाधारणकारणं, तर्हि साधारणकारणानि सर्वेषां कार्याणां प्रति कारणानि भवन्ति। यथा ईश्वरः, ईश्वर इच्छा, ईश्वरज्ञानम्, ईश्वरकृतिः, धर्माधर्मौ, कालः, दिक् इत्येतेषां सर्वेषां कार्याणां प्रति कारणत्वं वर्तते। कालः अत्र अतीतादिव्यवहारं प्रति तत्र निमित्तकारणम् इति वयं वदामः। कालं विना किमपि कार्यं न उत्पद्यते। तर्हि अत्र अतीतादि इति किमर्थम् अत्र उक्तम् इति चेत् अतीतादि इति वदनस्य का आवश्यकता? व्यवहारहेतुः कालः इति वदतु इति चेत् केवलं व्यवहारहेतुः कालः इति वयं वदामः चेत् तदानीम् आत्मनि अथवा आकाशे अतिव्याप्तिः भवति। तर्हि यथा जीवात्मा स्वकीयं व्यवहारं प्रति कारणमस्ति, तर्हि केवलं व्यवहारहेतुः इति वयं वदामः चेत् आत्मनि अतिव्याप्तिः भवति। व्यवहारं प्रति कारणत्वम् इति वयं वदामः चेत् जगति यो कोऽपि व्यवहारः भवति, यो कोऽपि ज्ञानजनकशब्दप्रयोगः भवति, तस्य तादृशज्ञानजनकशब्दप्रयोगं प्रति ईश्वरस्य ज्ञानम्, ईश्वरस्य साधारणकारणत्वं वर्तते एव।
एवं जीवात्मनः स्वकीयं कार्यं प्रति व्यवहारं प्रति कारणत्वं वर्तते। तर्हि केवलं व्यवहारहेतुः इति वयं वदामः चेत् आत्मनि अतिव्याप्तिः भवति, एवम् आकाशे अपि अतिव्याप्तिः भवति। आकाशस्य विशेषगुणः वर्तते शब्दः। तर्हि जगति यः कोऽपि व्यवहारः शब्दप्रयोगः यत्र कुत्रापि व्यवहारः तत्र शब्दप्रयोगेण एव भवति। तर्हि शब्दस्य समवायिकारणमस्ति आकाशः। तर्हि अतः एतादृशशब्दप्रयोगं प्रति आकाशस्य कारणत्वं वर्तते। तर्हि व्यवहारहेतुः इति वयं वदामः चेत् आकाशे अतिव्याप्तिः भवति। तद्वारणाय अतीताति इति वयं वदामः। तर्हि तत्र आत्मनि अथवा आकाशे अतीतत्वम् अथवा वर्तमानत्वम् इति व्यवहारः नास्ति। अतः अतीतादिव्यवहारहेतुः इति वयं वदामः चेत् तदानीम् अतिव्याप्तिः न भवति। तर्हि इदानीम् अग्रे अस्ति प्राच्यादिव्यवहारहेतुः दिक्, सा च एका विद्धि नित्या च। इदानीं दीपिकायाम् उक्तं दिशः लक्षणम् आह प्राचीति दिगपि कार्यमात्रे निमित्तकारणम्। तर्हि प्राच्यादिव्यवहारहेतुं प्रति कारणमस्ति दिक्। तर्हि इदानीं प्राची इति पूर्वदिक्, प्रतीचि पश्चिमदिक्, उदीचि उत्तरदिक्, अवाचि दक्षिणदिक् इत्यादि शब्दप्रयोगाः सन्ति, ज्ञानजनकशब्दप्रयोगाः सन्ति। तादृशशब्दप्रयोगं प्रति असाधारणकारणमस्ति दिक्। तर्हि एतादृशव्यवहारः तु कालमाध्यमेन न सम्भवति। अतः अत्र पृथक् द्रव्यं दिक् इति पृथक् द्रव्यं स्वीकृतं। सा च दिक् एका एव अस्ति। यथा तत्र कालस्य विषये कालः एकः खण्डः, दिक् अपि एका वर्तते, परन्तु तत्र उपाधिभेदात् एतादृशभेदः पृथक् दृश्यते। तत्र प्राची पूर्वदिक्, उत्तरदिक्, दक्षिणदिक् इति एवं रीत्या उपाधिवशात् एतादृशं दृश्यते। तत्र उदयाचल सूर्योदयः यत्र भवति, उदयाचलपर्वतेन सह मूर्तद्रव्याणां यः संयोगः जायते तम् आश्रित्य एव इयं प्राची इति व्यवहारः क्रियते। तर्हि तत्र सूर्यक्रियया सह यः सम्बन्धः तमाधारीकृत्य एतादृशव्यवहारः प्राची, प्रतीचि, उदीचि इत्यादिकं। तर्हि कालः विद्धि नित्या च, कालः दिक् विद्धि नित्या च। इयमपि दिक् सर्वव्यापिनी विद्धि वर्तते, सर्वत्र वर्तते, तथा च तस्य उत्पत्तिनाशः नास्ति। अतः सा नित्या। तर्हि दिशः लक्षणम् आह प्राची इति दिगपि कार्यमात्रे निमित्तकारणं। तर्हि यथा कालः सर्वकार्येषु निमित्तकारणं भवति, तथैव दिक् अपि कार्यमात्रे निमित्तकारणं भवति। किमर्थम् इति चेत् यदा कस्यचित् द्रव्यस्य उत्पादनं भवति तदानीं तत्र दिशः व्यवहारः एव भवति। तत्र कुत्र एतादृशकार्यं जातम् इति वयं वदामः चेत् कस्याञ्चित् दिशि एव अवस्थितिः सम्भवति कार्यस्य, मूर्तद्रव्यस्य। तत्र दिग् विना, दिशं विना देशान्तरप्राप्तिः वा कल्पयितुं न शक्नुमः। इत्युक्ते देशम् आधारीकृत्य एव तत्र व्यवहारः भवति। अतः कालः दिशः अनयोः साम्यं, महत् साम्यं वर्तते। द्वयमपि वयं पश्यामः चेत् नित्यः विभुः वर्तते, द्वयमपि निमित्तकारणं वर्तते। व्यवहार अतीतादिव्यवहारहेतुं प्रति कारणमस्ति कालः, प्राच्यादिव्यवहारं प्रति हेतुः अस्ति दिक् इति अद्यतनविषयः। धन्यवादः, नमस्कारः।